शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृत गीताश्रवणाय सर्वेषां स्वागतम्। इदानीं वयं गीतायाः अष्टादशाध्यायं पठामः। अष्टादशाध्याये पञ्चदश श्लोकः पठितः अस्माभिः। पञ्चदशश्लोकपर्यन्तं विषयः कः इत्युक्ते कस्य यस्य कस्यचित् कर्मणः कर्ता कः इति अत्र विषयः। कर्मणः कर्ता इत्युक्ते अहमेव कर्ता इति वयं सर्वे चिन्तयामः खलु। परन्तु ज्ञानी कथं चिन्तयति, अज्ञानी कथं चिन्तयति, ज्ञानी कथं चिन्तयति इति अत्र विषयः। ततः प्राक् श्रीकृष्णेन किमुक्तं, कर्मणः फलं त्रिविधं भवति इत्युक्तम्। अनिष्टं वा भवति, इष्टं वा भवति, मिश्रं वा भवति इति। अनिष्टम् इष्टं मिश्रं च त्रिविधं कर्मणः फलम् इति, त्रिविधं फलं भवति इति श्रीकृष्णेन उक्तम्। अनन्तरं च अत्र कर्म कर्तुं साधनानि कस्यचित् कर्मणः सिद्ध्यर्थं कानि कानि अपेक्ष्यन्ते इति अत्र उक्तम्। कस्यचित् कर्मणः सिद्ध्यर्थं कर्मफलसिद्ध्यर्थं कानि तत्र अपेक्षितानि कारणानि कानि इत्युक्ते अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टा इति चतुर्दशश्लोके तत्र उक्तम्। अधिष्ठानम् इत्युक्ते शरीरमेव, भोगायतनं शरीरम् इत्युक्तम् उक्तं खलु। तत्रापि कर्ता कः, कर्ता इत्युक्ते विज्ञानात्मा अहम् अहम् इति भावना वर्तते। सः कर्ता इति। शall I continue? Please, sir, please go. कर्ता इति। अनन्तरं च कर्ता इत्युक्ते अन्तःकरणं, तत्र अहङ्कारः कर्ता इति। करणं च पृथग्विधम्, इन्द्रियाणि सर्वाण्यपि करणं, तत्र इन्द्रियाणि विषयाणां ग्रहणे साधनानि इति। अनन्तरं च विविधाः चेष्टाः, अस्माकं शरीरस्य चेष्टाः, इन्द्रियाणां च चेष्टाः भवन्ति, ताः चेष्टाः। अनन्तरं दैवं, दैवमेव अर्थात् शङ्कराचार्याणां भाष्ये इन्द्रियाणाम् अधिष्ठानदेवताः सन्ति खलु, तेषां तत्र किं तेषामपि तत्र अनुग्राहकम् अथवा अनुग्रहः, तेषामपि अनुग्रहः अपेक्षितः इति तत्र उक्तम्। एतानि पञ्च कारणानि सर्वेषां कर्मणां सिद्ध्यर्थम् एतानि पञ्च कारणानि इति उक्तम्। इदानीं षोडश श्लोके किं कर्ता कः इति पुनः विचारः। कर्ता कः, एतानि सर्वाण्यपि अविद्यया परिकल्पितानि, माया परिणामानि एव एतानि सर्वाण्यपि। माया इत्युक्ते तत्र प्रकृतिः इति उक्तं खलु। प्रकृतेः महान् महतो अहङ्कारः, अहङ्कारात् तन्मात्राणि पञ्चतन्मात्राणि भवन्ति, ततः पञ्चभूतानि भवन्ति। तेभ्यः अस्माकं शरीरं सर्वम् उत्पन्नं खलु। अतः अविद्यापरिकल्पितानि एतानि सर्वाणि इति खलु अस्माकं सिद्धान्तः। अतः कर्ता कः, परिकल्पितानि एतानि सर्वाणि सन्ति। आत्मा इत्युक्ते असङ्गः केवलः इति वयं पठामः। साक्षी केवलः निर्गुणः इत्येवं वयं पठामः। एवं कर्ता कः शरीरे इति अत्र विषयः ज्ञातव्यः, अत्र विषयः अत्र चर्चितः। षोडश श्लोकं पठतु श्रीनिवास। तथैव आचार्य। तत्रैवं सति कर्तारमात्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः। एवं सति, एवं एवं अन्यः शब्दः, सति अन्यः शब्दः। एवं सति, तत्र एवं सति कर्तारम् आत्मानं केवलं तु यः पश्यति अकृतबुद्धित्वात् इति एक एव शब्दः। अकृतबुद्धित्वात् न स पश्यति
दुर्मतिः इति पदविभागः। एवं सति इत्युक्ते पूर्वोक्तानि पञ्च कर्मणां सिद्ध्यर्थं कारणानि। पूर्वोक्तानि पञ्च इत्युक्ते अधिष्ठानं तथा कर्ता इत्यादि उक्तानि खलु तत्र चतुर्दश श्लोके। तानि अत्र कर्माणि कुर्वन्ति। तत्र एवं सति पूर्वोक्तैः पञ्चभिः कर्माणि क्रियन्ते खलु। कर्मणां कर्तृत्वं कुत्र अस्ति इत्युक्ते पूर्वोक्तैः पञ्चभिः एव कर्म क्रियते। एवं क्रियमाणे सति एवं एवं सति अर्थात् वैल् इट् इस् सो इति। एवं सति इत्युक्ते वैल् इट् इस् सो कथं कथम् इत्युक्ते पञ्चभिः करणैः अथवा पञ्चभिः करणैः कर्माणि सर्वाणि क्रियन्ते खलु। एवं सति एवं क्रियमाणे सति कर्तारम् आत्मानं चिन्तयति। कर्ता आत्मा एव कर्ता। आत्मा इत्युक्ते शरीरेन्द्रियसङ्घातः आत्मा इति न भावयति, परन्तु आत्मा एव कर्ता इति भावयति। कस्मात् कारणात् एवं चिन्तयति इत्युक्ते अध्यासवशात्। शरीरेन्द्रियसङ्घात एव आत्मा इति चिन्तयति। शरीरेन्द्रियसङ्घातः एव आत्मा इति तस्य सामान्यजनानां सर्वेषामपि भावना एवं भवति। अतः एवं स चिन्तयति आत्मा कीदृशः इत्युक्ते आत्मा केवलः इति। आत्मानं केवलम् इत्युक्ते केवल इति शब्दः आत्मा इति शब्दस्य विशेषणं। केवलः केवलः आत्मा। आत्मानं केवलम् इति द्वितीय एकवचने वर्तते। आत्मानं केवलं अथवा केवलम् आत्मानं कर्ता इति सः चिन्तयति। कर्तारं मन्यते सः। केवलम् आत्मानं कर्ता इति मन्यते सः इति मूर्खः इति। मूर्खः इत्युक्ते अज्ञानी। सर्वे वेदान्त अनभिज्ञाः सर्वेपि अज्ञानिनः इति खलु अस्माकं वचनम्। एवं केवलं केवलम् इति शब्दस्य अत्र व्याख्याने शङ्कराचार्याणां व्याख्याने अन्येषां व्याख्याने अपि कानिचन शब्दानि उक्तानि। अत्र केवलं केवलम् इत्यत्र शङ्कराचार्याः किं लिखन्ति? दुर्मतित्वस्य आत्मानं केवलम् आत्मानमेव केवलं शङ्कराचार्याः न लिखितवन्तः। अत्र मधुसूदनसरस्वत्याः व्याख्याने सत्तास्फूर्तिरूपं विरुद्धं केवलं साक्षी चेता केवलो आत्मानं केवलं पश्यति। साक्षी कीदृशः इत्युक्ते आत्मा केवलः। साक्षी साक्षी चेता केवलो निर्गुणश्च इति वाक्यं वर्तते खलु। उपनिषद्वाक्यं वर्तते। साक्षी चेता। साक्षी इत्युक्ते अत्र कर्तृत्वं नास्ति। चेता इत्युक्ते केवलं ज्ञानस्वरूपः। केवलः केवलः इत्युक्ते तत्र किमपि कर्म लेपः नास्ति इति। निर्गुणश्च तत्र गुणानां किं प्रभावः तत्र नास्ति इति। साक्षी चेता केवलो निर्गुणश्च इति पूर्वमपि अस्माभिः पठितं खलु। ब्रह्म शुद्धब्रह्म इत्युक्ते निर्गुणं ब्रह्म इत्युक्ते नित्य शुद्ध बुद्ध मुक्तस्वभावं ब्रह्म इति पठितमस्ति। नित्यम् इत्युक्ते यत् सार्वकालिकं सत्यं सत्। नित्यम् इत्युक्ते सत्। एवमेव नित्यं शुद्ध। शुद्ध इत्युक्ते कः? शुद्धम् इत्युक्ते तत्र कर्मलेपः नास्ति इति। सर्वेषाम् अस्माकं कर्मलेपः वर्तते, परन्तु आत्मनः कर्मलेपः नास्ति इति शुद्धः इति। कर्मणा न बध्यते। कर्मणा न सम्बध्यते इति वा। नित्य शुद्ध बुद्ध। बुद्ध इत्युक्ते ज्ञानस्वरूपः अविकारी इति सर्वे शब्दाः अस्माभिः पठिताः खलु। एवं केवलः इत्युक्ते आत्मा केवलः निर्गुणः साक्षी इत्यादीनि सर्वाणि अपि शब्दानि आत्मानं किं दर्शयितुम् अथवा आत्मानं किं निर्देशितुम् इति न शक्नुमः। विशेषणानि इत्यपि न कर्तुं वक्तुं शक्यते। विशेषणानि इत्यपि लक्षणार्थानि विशेषणानि इति शङ्कराचार्यैः उक्तं। सत्यं ज्ञानमनन्तं कर्म इत्युक्ते सत्यं ज्ञानमनन्तम् इति शब्दाः लक्षणार्थाः विशेषणाः। लक्षणम् इत्युक्ते डेफिनेशन् डिफैनिङ्ग् एड्जेक्टिव्स् इति तत्र उक्तं। न तु नीलोत्पलवत् विशेषणानि न परन्तु लक्षणार्थानि विशेषणानि इति तत्र उक्तम्। अत एव विशेषणानि इति न वक्तव्यम्। परन्तु
अन्यः शब्दः नास्ति इति कारणात् लक्षणार्थानि विशेषणानि ते दट् दे themselves describe or define the आत्मा इति इत्येवम् आत्मानं केवलं यः पश्यति आत्मानं कर्तारं पश्यति आत्मा एव कर्ता इति पश्यति कस्मात् कारणात् पश्यति इत्युक्ते अकृतबुद्धित्वात् अकृतबुद्धिः इत्युक्ते किम् न कृता बुद्धिः यस्य सा कृतबुद्धिः कोतं कृता बुद्धिः इत्युक्ते कः संस्कृता बुद्धिः कथं संस्कृता भवति बुद्धिः इत्युक्ते शङ्कराचार्याः लिखन्ति वेदान्त आचार्योपदेश न्यायैः अकृतबुद्धित्वात् इति ते लिखन्ति वेदान्त आचार्योपदेश न्यायैः वेदान्तशास्त्रस्य अध्ययनम् इत्युक्ते गुरोः सकाशात् अध्ययनं श्रवण मनन निधिध्यासनं गुरोः सकाशात् शृणोति अनन्तरं मननं करोति निधिध्यासनं करोति निधिध्यासनम् इत्युक्ते आत्मानुसन्धानं करोति इति सोपानानि सन्ति तत्र इंटरनेट् मध्ये कश्चित् लोपः वर्तते इदानीं श्रूयते वा श्रीनिवास यस सर यस पुनः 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 कनेक्ट् अभवत् खलु पुनः सम्बन्ध यस यू इदानीं कैन पुनः कैरी ऑन कनेक्ट् फ्रॉम अभवत् दिस यू कैन कैरी ऑन ओके अकृतबुद्धित्वात् असंस्कृतबुद्धित्वात् असंस्कृतबुद्धिः कथा कस्मात् कारणात् इत्युक्ते गुरोः सकाशात् श्रवणं न कृतवान् श्रवण मनन निधिध्यासनानि न कृतवान् एवमेव वैराग्याभ्यासं न कृतवान् श्रवणादीनि एकत्र वैराग्याभ्यासः अन्यत्र इति पक्षद्वयमिति मया बहुवारम् उक्तं खलु एवं पश्यति अकृतबुद्धित्वात् न स पश्यति आत्मतत्त्वं स न पश्यति कर्मणां तत्त्वमपि न पश्यति आत्मनः तत्त्वं न पश्यति अहं कर्ता पश्यति स दुर्मतिः दुष्टा मतिः यस्य स दुर्मतिः इति दुष्टा मतिः अहं कर्ता इति चिन्तनमेव तत्र दुष्टत्वं दुष्टत्वं नाम किम् अथवा दुर्मतित्वं दुर्मतित्वं किम् इत्युक्ते अहमेव कर्ता इति चिन्तनं दुर्मतित्वं तत्र तस्य मतिः नास्ति असंस्कृता बुद्धिः अस्ति इति तत्र तत्र व्याख्याकारः अन्यदपि लिखितवन्तः अकृतबुद्धिः कथं भवति बहवः जनाः ये जनाः चार्वाकाः सन्ति बौद्धाः सन्ति वेदान्तशास्त्रं न अङ्गीकुर्वन्ति खलु ते शरीर आत्मवादिनः खलु बौद्धाः चार्वाकाः इति सर्वे एते नैयायिकः अपि तत्र मधुसूदनसरस्वत्याः व्याख्याने तार्किकाः अपि देहादिव्यतिरिक्तः आत्मा इति जानन्ति देहादिव्यतिरिक्तः आत्मा इति जानन्ति परन्तु आत्मा एव कर्ता इति ते मन्यन्ते आत्मा कर्ता इति नैयायिकाः अर्थात् तार्किकाः मन्यन्ते कस्मात् कारणात् इत्युक्ते दुर्मतिः कस्मात् कारणात् इत्युक्ते विवेकप्रतिबन्धकपापेन मलिना बुद्धिः इति मधुसूदनसरस्वत्याः व्याख्याने वर्तते विवेकप्रतिबन्धकपापेन पापः पापं वर्तते पापं किं करोति इत्युक्ते अस्माकं विवेकस्य प्रतिबन्धकं भवति विवेकः इत्युक्ते किं नित्यानित्यवस्तुविवेकः विवेचनं कर्तुं प्रतिबन्धः वर्तते रागद्वेषादयः कारणानि सन्ति तेषां कारणात् किमपि तत्र आत्मविवेकं कर्तुं वा नित्यानित्यवस्तुविवेकं कर्तुं वा मनः तत्र न गच्छति एव अनेकेषु वस्तुषु व्यापृतं भवति मनः संग्रहणे एव व्यापृतं भवति मनः अतः एव तत्र पापवशादेव विवेकहीनः श्रवणादि न कृतवान् विवेकप्रतिबन्धकपापेन मलिना बुद्धिः इति ते लिखन्ति एवम् अकृतबुद्धित्वात् अज्ञानी किं करोति इत्युक्ते आत्मा एव कर्ता इति सः मन्यते तद्विपरीतेन ज्ञानी कथं मन्यते ज्ञानी किं मन्यते ज्ञानी कथं चिन्तयति संस्कृतात्मा अत्र अत्र दुर्मतिः सुमतिः कथं चिन्तयति इति अनन्तरश्लोके अनन्तरश्लोकं पठतु श्रीनिवास एव आचार्य यस्य नाहं कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि न इमान् लोकान् न हन्ति न निबध्यते
भवतः इंटरनेट मध्ये कश्चित् लोपः कश्चित् समस्या काचित् समस्या वर्तते परन्तु अहम् इदानीं कंटिन्यू करोमि यस्य न अहङ्कृतः भावः यस्य न अहङ्कृतः भावः बुद्धिः यस्य न लिप्यते हत्वा अपि सः इमान् लोकान् न हन्ति न निबध्यते इति एवम् अत्र वाक्यं किम् यस्य यस्य इत्युक्ते संस्कृतात्मा यः भवति तस्य इति संस्कृतात्मा पूर्वम् असंस्कृतात्मा इदानीं तु संस्कृतात्मा संस्कृतात्मनः इति षष्ठी एकवचनं संस्कृतात्मनः यस्य इत्युक्ते संस्कृतात्मनः न अहङ्कृतो भावः अहङ्कृतः भावः अहं कर्ता इति भावना न भवति अहङ्कृत इत्युक्ते अहं कर्ता इति भावना यस्य न भवति यस्य बुद्धिः बुद्धिः इत्युक्ते अत्र बुद्धिः इत्युक्ते कथम् अहमात्मा इति बुद्धिवृत्तिः इति स्वीकरणीया अत्र यस्य बुद्धिः न लिप्यते अहमात्मा इति भावना वर्तते अहमात्मा इति बुद्धिवृत्ति वृत्ति इति वयं जानीमः खलु कथं ब्रह्मा अपि कथं ज्ञायते इत्युक्ते बुद्धिवृत्त्या एव ज्ञायते खलु मनः एव मनुष्याणां तत्र कारणं बन्धमोक्षयोः आत्मानं ज्ञातुमपि मनः एव कारणं खलु मनः एव कारणम् आत्मानमपि ज्ञातुं कथं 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 श्रवणमननादीनि कथं क्रियन्ते मनसा एव क्रियन्ते खलु मनसैवानुद्रष्टव्यम् इत्यपि उपनिषद्वाक्यं वर्तते मनसा एव अनुद्रष्टव्यं मनसैवानुद्रष्टव्यम् इति वाक्यं वर्तते अतः मनसा कथं दृश्यते इत्युक्ते चिन्तनम् इत्युक्ते किम् आत्मविवेकः इत्युक्ते कः विवेकः कः चिन्तनमेव खलु श्रवणं सर्वमपि चिन्तनमेव श्रवणं मननं तत्रापि चिन्तनमेव निदिध्यासनं बुद्धिवृत्तीनां प्रवाहः यथा शङ्कराचार्याः वदन्ति तैलधारावत् तुल्यप्रत्ययसन्ततिः असङ्कीर्णा च अतत्प्रत्ययैः इति ते वदन्ति खलु एवं तुल्य प्रत्ययसन्ततिः एवं तत्र निदिध्यासने एवं भवति खलु तत्र बुद्धिवृत्त्या एव वयं ब्रह्म इति पश्यामः ब्रह्म इति ज्ञास्यामः अनन्तरं वृत्तिः अपि क्षीयते सामान्यतया किं भवति कश्चित् वस्तु अस्माकं पुरतः वर्तते खलु वस्तुनः ज्ञानं भवति अर्थात् वृत्तिव्याप्तिः फलव्याप्तिः इति शब्दद्वयं वर्तते वृत्त्या व्याप्तमस्ति फलमपि तत्र व्याप्तमस्ति फलमपि व्याप्तमस्ति वृत्तिव्याप्यत्वं फलव्याप्यत्वम् इति परन्तु ब्रह्मणः विषये फलव्याप्यत्वं न भवति यदि फलव्याप्यत्वं भवति चेत् ब्रह्म अपि कश्चित् वस्तुः भवति खलु ब्रह्म अपि अस्माकम् इन्द्रियाणां पुरतः कश्चित् विषयः भवति यदा वयमेव कश्चन द्रष्टारः अहमेव कर्ता न अहमेव द्रष्टा अहमेव केवलः अहमेव तत् चैतन्यम् इति यदा यथा ज्ञानं भवति तत्र अहम् इति तत्र निर्गच्छति एव यदा तत्र वृत्तिव्याप्यत्वं भवति बुद्धेः वृत्त्या एव आत्मनः ज्ञानं भवति खलु तदनन्तरं बुद्धिः किं भवति बुद्धिः अपि लीयते केवलं ब्रह्म तत्र अवशिष्यते इति खलु अस्माकं विषयः अस्मिन् सन्दर्भे कश्चित् श्लोकः वर्तते अहङ्कारः धियं ब्रूते अहङ्कारः वर्तते खलु धियं ब्रूते किं सुप्तं मां प्रबोधय इति अहम् इदानीं सुखी अस्मि मां प्रबोधय ज्ञानम् इत्यादिकं मास्तु यदि ज्ञानं भवति चेत् किं भवति त्वं न भविष्यसि अहं न भविष्यामि एतत् जगत् अपि न भविष्यति इति कश्चित् श्लोकः वर्तते एवं बुद्धिः यस्य न लिप्यते इत्युक्ते बुद्धिशब्देन तत्र बुद्धिवृत्तिः स्वीकरणीया अहमात्मा इति बुद्धिवृत्तिः तत्र बुद्धिः यस्य न लिप्यते इत्युक्ते अन्तःकरणेन सह लेपः न भवति अन्तःकरणेन सह लेपः न भवति अहम् अन्तःकरणं नास्मि इति भावना अहम् अन्तःकरणं नास्मि इति तत्र बुद्धिः यस्य न लिप्यते इत्युक्ते अस्माकम् अहमात्मा इति बुद्धिवृत्तिः खलु तस्य तत्र अन्तःकरणस्य लेपः न भवति अहम् अन्तःकरणम् इति भावना न भवति एव अन्तःकरणेन सह न कश्चित् सम्बन्धः वर्तते तत्र बुद्धिः यस्य न लिप्यते किम् अनन्तरं च
हत्वा अपि स इमान् लोकान् सः तादृशः ज्ञानी इमान् सर्वान् लोकान् हत्वा अपि अत्र हननक्रिया अत्र न उद्दिष्टः हननक्रिया न उद्दिष्टा कस्मात् कारणात् इत्युक्ते उपनिषत्सु अन्यत्रापि वयम् अस्माभिः दृष्टं यथा कठोपनिषदि अपि दृष्टं खलु कठोपनिषदि नायं हन्ति न हन्यते नायं हन्ति न हन्यते इति अत्रैव दृष्टं परन्तु हननक्रियाविषये कठोपनिषद् मन्त्रमपि वर्तते एवं हननक्रिया कस्मात् कारणात् उच्यते इत्युक्ते कर्म यत्किमपि वा भवतु अल्पं कर्म वा भवतु उग्रं कर्म वा भवतु लोकदृष्ट्या तत् उग्रं कर्म परन्तु ज्ञानिदृष्ट्या तत् अकर्म एव लोकदृष्ट्या किमपि अल्पं कर्म भवति किमपि उग्रं कर्म भवति किमपि दुष्टं कर्म भवति एवं भवन्ति खलु परन्तु ज्ञानिदृष्ट्या तत् अकर्म एव भवति ज्ञानी अधर्मकार्याणि करोति वा ज्ञानी कदापि अधर्मकार्याणि न करोति ज्ञानी इत्युक्ते कर्मलेपः न भवति सः यत्किमपि कर्तुं शक्नोति इति न चिन्तनीयं ज्ञानी यत्किमपि कर्तुं शक्नोति अहं ज्ञानी इति कृत्वा अहं पापाभ्यां किम् अतीतः इदानीं अहं एवं चिन्तयामि चेत् अहम् अज्ञानी एव पुण्यकर्माणि करोमि इति ज्ञानी चिन्तयति चेत् तस्य रागद्वेषादयः सन्ति पुण्यकर्माणि करोमि अथवा पापं कर्म करोमि पापकर्मणः फलं न भवति इति चिन्तयति चेत् सः कीदृशः भवति सः मूर्खः एव भवति सः मूर्खः एव भवति रागद्वेषादयः सन्ति अज्ञानी इत्येव चिन्तनीयम् अतः ज्ञानी इत्युक्ते सर्वाणि धर्मकर्माणि कृत्वा एव चित्तशुद्धिं प्राप्य तदनन्तरं श्रवणादीन् कृतवान् सः कदापि कुत्रापि अधर्मकार्याणि अथवा दुष्टकार्याणि न करोति तद् अस्माकं मनसि सम्यक् स्थापनीयम् ज्ञानी इत्युक्ते किमपि कर्म कर्तुं शक्नोति इति न ज्ञानी यद्यद् कर्म करोति तत् सः पूर्वमेव चित्तशुद्धिं प्राप्य अनन्तरं च एवं एतां स्थितिं प्राप्तवान् ज्ञानी इदानीम् अस्ति अतः ज्ञात्वापि स इमान् लोकान् हननक्रिया इति क्रिया न विवक्षिता अत्र सर्वत्र उदाहरणरूपेण हननम् इति उक्तम् एवं हत्वा अपि स इमान् लोकान् न हन्ति कस्मात् कारणात् न हन्ति इत्युक्ते तस्य कर्म अकर्म भवति इति कारणात् न निबध्यते अर्थात् कर्मफलभोक्ता न भवति इति न निबध्यते वयं सर्वेपि कर्मणां फलैः बध्यन्ते वयं सर्वे परन्तु ज्ञानिविषये किं कश्चित् जनकः वा रामः वा इति राजर्षयः ज्ञानिनः ते अपि राज्यपालनं कृतवन्तः राज्यपालनसमये कस्यचित् दण्डः दापनीयः कस्मैचित् दण्डः दातव्यः कस्मैचित् किम् अन्यत् धनं दातव्यं किमपि वा पुण्यकर्माणि करोति पापकर्माणि करोति लोकदृष्ट्या परन्तु तस्य विषये किं कर्मलेपः एव नास्ति यानि यानि कर्माणि क्रियन्ते तानि सर्वाण्यपि अकर्म रूपेण एव तिष्ठन्ति इदानीं समयः जातः वा अस्ति समयः वर्तते अनन्तरश्लोकं पठतु श्रीनिवास ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना इति एक एव वाक्यम् एक एव शब्दः करणं कर्म कर्ता इति त्रिविधः कर्मसङ्ग्रहः इति पुनः अन्यः एक एव शब्दः ज्ञानं प्रथमपादेन पादे द्वितीयपादे किमुक्तं तत्र कर्मचोदना इत्युक्ते किम् आत्मा अकर्ता इति वयं जानीमः तर्हि कर्मणां प्रवर्तकः कः आत्मा अकर्ता तर्हि कर्मणां प्रवर्तकः कर्मणां चोदकः प्रचोदकः कः इति अत्र विषयः एवं कुरु एतत् प्राप्तव्यम् इत्यादि रूपेण कर्मणां प्रचोदकः कश्चित् अपेक्षते खलु तादृशः कर्मणां प्रचोदकः अथवा द पर्सन हू instigates you propels you for action कर्मणां प्रचोदकः कः
इति अत्र विषयः। चोदनम् इत्युक्ते प्रचोदनं कर्मणां किं तत्र प्रवर्तकः प्रवर्तनम् अथवा प्रवर्तयितृत्वम् इति वा। एवं ज्ञानम् इति शब्दः अत्र सम्यक् ज्ञातव्यः। ज्ञानम् इति शब्देन कस्यचित् लेखिन्याः ज्ञानं पुस्तकस्य ज्ञानम् इति न स्वीकरणीयम्। अत्र करणव्युत्पत्तिः इति वर्तते। ज्ञायते अनेन इति ज्ञानम् इति। ज्ञायते अनेन इति ज्ञानम् अस्माकं सर्वेषामपि किं कश्चन अस्माकं वासनानाम् अनुसारेण अस्माकं संस्काराणाम् अनुसारेण अस्माकं श्रवणादीनाम् अनुसारेण काचित् किं किं वक्तव्यं किं तत्र ज्ञानमित्युक्ते अस्माकं आङ्ग्लभाषायां विजन् आफ् लैफ् अथवा अण्डर्स्टाण्डिङ्ग् इति वदामः। अवगाहनं भवति सर्वेषां विषयाणां विषये सर्वेषां वस्तूनां विषये कश्चित् अवगाहनं भवति। उदाहरणतया कश्चित् मनुष्यः वर्तते, तस्य धनसङ्ग्रहमेव तस्य किं जीवनस्य ध्येयः भवति। ध्येयं भवति। धनसङ्ग्रहमेव उत्तमं, धनमेव सङ्ग्रहणीयः इति कश्चित् चिन्तयति। अन्यः किं चिन्तयति, न न न, धनसङ्ग्रहम् उत्तमं नास्ति, तदपेक्षया विद्या विद्या ग्रहणं विद्याग्रहणमेव अथवा विद्यायाः सम्पादनमेव उत्तमम् इति कश्चित् चिन्तयति। अर्थात् तस्य ज्ञानम् अन्यत्, धनसङ्ग्रहकर्ता कश्चित् वर्तते खलु, तस्य ज्ञानम् अन्यत्। अर्थात् ज्ञानम् इत्युक्ते विषन्, तस्य ज्ञानम् अन्यत्। एतत् अन्यस्य ज्ञानम् अन्यत्। यः विद्यार्थी वर्तते तस्य ज्ञानम् अन्यत्। धनार्थी कश्चित् वर्तते खलु, तस्य ज्ञानम् अन्यत्। अर्थात् विजन् आफ् लैफ् इति अत्र विषयः। कथम् इत्युक्ते अग्रे श्लोकेषु श्रीकृष्णः तत्र सात्विकं ज्ञानं किं, राजसं ज्ञानं किं, तामसं ज्ञानं किम् इति उक्तवान्। सात्विकं ज्ञानं नाम यत्र अस्माकं पुरतः बहूनि वस्तूनि सन्ति, परन्तु सात्विकज्ञानी किं पश्यति, तत्र तेषु सर्वेष्वपि एकत्वं पश्यति। एतानि सर्वाण्यपि तत्र किं ब्रह्मणः न अविद्याकल्पितानि एतानि सर्वाणि वस्तूनि अविद्याकल्पितानि। अथवा एकत्र सर्वेषां मनुष्याणां जीवानां मध्ये अथवा सर्वेषु जीवेषु अथवा सर्वेषु प्राणिषु परमात्मा वर्तते इति चिन्तनम्। एवं सर्वेषु विषयेषु एकत्र बुद्धिः इति सात्विकं ज्ञानं। कश्चिदन्यः किं चिन्तयति, विविधं पश्यति। कश्चिदन्यः भिन्नत्वदर्शनं, तत्र भिन्नत्वदर्शनं अन्यस्य भवति। अन्यः मूढः कथं भवति, तामसः कथं भवति इत्युक्ते मूढग्राहेण इति श्रीकृष्णः वदति। मूढग्राहेण इत्युक्ते यत् यत् अथवा यत् मम पुस्तके वर्तते तदेव सत्यं, तद् भिन्नं सर्वमपि असत्यं। मम पुस्तके वा मम गुरुः वा यदुक्तवान् तदेव सत्यम्, अन्यत् सर्वमपि असत्यम् इति चिन्तनं। तत् तामसं ज्ञानं। सात्विकं ज्ञानम् इत्युक्ते भिन्नविषयेषु एकत्वबुद्धिः, अविभक्तं विभक्तेषु इति वक्ष्यमाणम् अस्ति। राजसबुद्धिः इत्युक्ते कीदृशं भवति, राजसज्ञानं भिन्नत्वदर्शनं, डिवैड् अण्ड् रूल् इति वदामः खलु, भिन्नत्वदर्शनं तेषां ज्ञानं। फण्डमेण्टलिस्ट् अथवा किं फण्डमेण्टलिस्ट् व्यू अथवा तादृशं ज्ञानं तामसं ज्ञानम्। अहं यद् वदामि तदेव सत्यम्, अन्यत् सर्वमपि असत्यम् इति सः सर्वान् हन्तुमपि उद्युक्तो भवति। तादृशं ज्ञानं तामसं ज्ञानम् इति। एवं ज्ञानमिति शब्देन अत्र ज्ञायते अनेन इति ज्ञानम्। अस्माकं विजन् आफ् लैफ् एकं वर्तते, तदनुसारेण इति ज्ञायते अनेन इति करणव्युत्पत्ति इति। करणव्युत्पत्ति इत्युक्ते अस्माकं विजन् एव कारणं भवति। तेन कारणेन वयं सर्वान् विषयान् वयं पश्यामः। एवं ज्ञानं ज्ञेयं। ज्ञेयम् इत्युक्ते सर्वे ज्ञेयविषयाः सन्ति, ये विषयाः सन्ति
धनविषये वा विद्याविषये वा भार्या विषये वा भर्तृविषये वा यत्किमपि भवतु। अनन्तरं च परिज्ञाता परिज्ञाता इत्युक्ते शङ्कराचार्याणां भाष्ये उपाधिलक्षणः अविद्याकल्पितः भोक्ता इति। उपाधिलक्षणः इत्युक्ते कः? उपाधिः तत्र अन्तःकरणोपाधि अन्तःकरणोपाधि अन्तःकरण अवच्छिन्नं चैतन्यं जीवः खलु खलु एवं जीवः खलु एवं जीवः एव अत्र उपाधिलक्षणः अविद्याकल्पितः भोक्ता अहम् अहं कर्ता इति चिन्तयति भोक्ता जीवः कस्मात् कारणात् एवं चिन्तयति इत्युक्ते अविद्याकारणादेव। ज्ञानं ज्ञेयं परिज्ञाता अथवा विज्ञानात्मा विज्ञानात्मा इति अपि न शङ्कराचार्याः स्पष्टतया लिखितवन्तः उपाधिलक्षणः अविद्याकल्पितः भोक्ता इति जीवः एव। ज्ञानं ज्ञेयः परिज्ञाता त्रिविध कर्मचोदना कर्मचोदना इत्युक्ते कर्मणां सर्वेषां चोदना त्रिविधा भवति इति। ज्ञानम् अस्माकं विजन आफ् लैफ् अस्माकं चोदकं भवति। विद्या प्राप्तव्या इति कस्यचित् ध्येयः वर्तते। धनं प्राप्तव्यम् इति कस्यचित् अन्यस्य ध्येयं वर्तते। एवं त्रिविध कर्मचोदना सर्वेषां कर्मणामपि प्रवर्तिका। चोदना इत्युक्ते सर्वेषां कर्मणामपि प्रवर्तिका। ज्ञानं ज्ञेयं परिज्ञाता इति त्रयः अपि। अनन्तरं तेन किं भवति इत्युक्ते किं प्राप्तव्यं किं हातव्यं हेयोपाद हानम् उपादानम् इति शब्दद्वयं वर्तते खलु। हानम् इत्युक्ते परित्यक्तव्यम् उपादानम् उपादेयम् इत्युक्ते किमपि स्वीकर्तव्यम् एतत् हेयम् एतत् उपादेयम् इति बुद्धिः तेन भवति इति। अस्माकं ज्ञानेन किं भवति एतत् हेयम् एतत् उपादेयम् इति भवति। अनन्तरं किं कारणं कर्म कर्तेति त्रिविधः कर्मसङ्ग्रहः। कर्मसङ्ग्रहः इत्युक्ते कर्मसिद्धिः। कर्मणां सिद्धिः कथं भवति इत्युक्ते पञ्चैतानि महाबाहो कारणानि निबोध मे इति श्रीकृष्णेन पूर्वमुक्तं। पञ्चैतानि कारणानि इत्युक्ते किम्? अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टाः दैवं चैव अत्र पञ्चमम् इति उक्तं खलु। तानि पञ्चैव पूर्वोक्तानि पञ्च कारणानि अत्र त्रिविधमिति तत्र त्रिधा राशीकृत्य इति शङ्कराचार्याः लिखन्ति। त्रिधा राशीकृत्य उक्तानि इति। पूर्वोक्तानि पञ्चैव अत्र त्रयः इति त्रिधा राशीकृत्य उक्तानि। किं? करणं कर्म कर्ता इति। करणम् इति पुनः करणव्युत्पत्तिः क्रियते अनेन इति करणम् इति। क्रियते अनेन इति करणम् अर्थात् इन्द्रियाणि मनश्च अस्माकम् इन्द्रियाणि मनः एतानि सर्वाण्यपि करणानि इति। करणं कर्म कर्मशब्देन अत्र व्याकरणे वयं यत् पठामः तत् स्वीकरणीयं। कर्म इत्युक्ते ईप्सिततमं कर्म। किमपि वस्तु तद् ईप्सितमस्ति अस्माभिः सर्वैः अपि ईप्सितं डिसैर्ड् ईप्सिततमम् अस्माभिः सर्वैरपि डिसैर्ड् काङ्क्षितम् ईप्सितं काङ्क्षितम् इति। ईप्सिततमं कर्म एतत् प्राप्तव्यम् इति भवति एतत् न प्राप्तव्यम् इति वा। एवं करणं कर्म कर्ता इत्युक्ते उपाधिलक्षणः। पुनः त्रिविधः कर्मसङ्ग्रहः इत्युक्ते कर्मसिद्धिः त्रिविधः भवति। कर्म संगृह्यते अस्मिन् इति कर्मसङ्ग्रहः इति। कर्म संगृह्यते अस्मिन् अथवा कर्मसिद्धिः अत्र भवति इति। कर्म प्रचोदकः वर्तते कर्मसिद्धिः अपि वर्तते। कर्म प्रचोदकः कः इत्युक्ते त्रिविधा भवति। कर्म प्रचोदना त्रिविधा भवति। प्रवर्तिका त्रिविधा भवति। ज्ञानम् एका प्रवर्तिका ज्ञेयम् अन्या प्रवर्तिका। ज्ञाता इत्युक्ते विज्ञान जीवः अविद्या कल्पितः भोक्ता अर्थात् जीवः एव। एवं त्रिविधा भवति। सर्वेषां कर्मणां तत्र प्रवर्तनं कथं भवति इत्युक्ते त्रिविधा भवति। कर्म फलसिद्धिः कथं भवति इत्युक्ते करणं कर्म कर्ता एतेषां कारणेन कर्मसिद्धिः भवति। अनन्तरश्लोकेषु वयं पुनः किं जानीमः इत्युक्ते अनन्तरश्लोकेषु ज्ञानं सात्विकं ज्ञानं किं राजसं ज्ञानं किं तामसं ज्ञानं किम् इति अनन्तरश्लोकेषु वयं ज्ञास्यामः। तत्र ज्ञानं ज्ञेयमिति सम्यक् मनसि स्थितमिति मन्ये। पुनः एकवारं शृण्वन्तु। ज्ञानम् इत्युक्ते वस्तुनः ज्ञानं वस्तुज्ञानम् इति न स्वीकरणीयम्।
वस्तुज्ञानं न, अस्माकं विजन् आफ् लैफ्, अस्माकम् अण्डर्स्टाण्डिङ्ग्, अस्माकम् अप्रोच् टु लैफ् इति आङ्ग्लभाषायां वदामः खलु, तदेव अत्र उक्तम्। ज्ञायते अनेन घटज्ञानं पटज्ञानम् इति न। अस्माकं संस्कारवशात् वा, अस्माकं विद्यावशात् वा, अस्माकं वासनानां वशात् वा, अस्माकं बुद्धिः एकस्मिन् मार्गे गच्छति, तदेव ज्ञानमिति। तेन कस्यचित् सात्विकं भवति, कस्यचित् राजसं भवति, कस्यचित् तामसं भवति इति। एवम् अग्रिमे अग्रे वयं द्रक्ष्यामः। एतावत्पर्यन्तं कश्चित् समस्या, कश्चित् प्रश्नः वर्तते वा? धन्यवादः अद्य आचार्य। त्रिवारं स्थगितमासीत्। प्रश्नः नास्ति आचार्य। तर्हि विरमामः। हरिः ओम् तत्सत्। श्वः पुनः मेलिष्यामः।